अत्र कक्षाया अत्र कार्यक्रमस्य अग्रे सारणं पुरस्सरम् अहम् अग्रे चलामि। अत्र अस्माकं मध्ये समुपस्थिताः सन्ति सारस्वती अतिथयः, डॉक्टर गिरिधारी पंडा महाभागाः। ते अत्र आगत्य अस्मान् उद्बोधयन्तु। यतोहि क्षम्यतां महोदय, अहं कालातिक्रमणम् अत्र जातम्, एतस्मात् कारणात् साक्षादेव अहम् अत्र चलामः। प्रोफेसर डॉक्टर गिरिधारी पंडा महाभागाः ते अत्र आगच्छन्तु कृपया। ओम नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यं जगन्नाथाय ते नमः। हरियाणा केंद्रीय विश्वविद्यालयस्य अस्यां संगोष्ठ्यां ये खलु विद्वांसः अत्र समुपस्थिताः सन्ति, सम्माननीयाः शास्त्रान्तरेषु निपुणाः विनय कुमार पांडे महोदयाः, आचार्याः विद्वद्वराः रणवीर सिंह महोदयाः, जेएनवी इत्यस्य प्राचार्य महोदयाः, संचालकाः सुहृद्वर्याः, तकनीक ज्ञानेषु दक्षाः, साहित्यशास्त्रेषु निपुणाः, शास्त्रान्तरेषु अपि प्रवीणाः, डॉक्टर विपिन कुमार झा महोदयाः, सुरेश गुप्ता महोदयाः, अन्ये विद्वांसः, सर्वेभ्यो नमो नमः। अत्र गुणवत्ता परक संस्कृत शोधः इति विषयम् आधारीकृत्य चर्चा प्रचलति। पंचम दिनं विद्यते। यदा मया श्रुतं दृष्टम् अपि विषयः सत्यम् एव। अधुना अस्मिन् समये शोधस्य यादृशी आवश्यकता विद्यते, तादृशी आवश्यकता अपि तकनीक ज्ञानस्य प्रयोजनं विद्यते। अतः मम शोध विषयः तत्र शोध प्रबन्धस्य भाषा सौष्ठवं, तत्र संगणक यन्त्रस्य अपि तस्मिन् सौष्ठवे आवश्यकता का इत्यपि अहम् अत्र उपस्थापनं करोमि। निमेष अतः स्क्रीन शेयर कर्तुं शक्नोमि वा महोदय? कर्तुं शक्यते। नागच्छति। बिन्दुत्रय मध्ये कथं नागच्छति? न, बिन्दुत्रय अनन्तरम् अस्ति। अच्छा, प्रेजेंट नाउ। आम् प्रेजेंट नाउ। आगच्छति। दृश्यते। स्लाइड शो रूपे परिचालयतु कृपया। स्लाइड शो।
अनम्यूट कृत्वा कृपया। अनम्यूट करोतु कृपया। कुत्र आम् फ्रॉम बिगिनिंग यस् आम तत्र संस्कृत संगणक शोध परिप्रेक्ष्ये शोध प्रबन्धस्य भाषा प्रथमतः वयम् आलोचयामः का नाम भाषा तत्र परस्परम् अवबोधनार्थं यस्याः प्रयोगः विद्यते भावाविवेगस्य प्रकटनार्थं यस्याः प्रयोगः विद्यते सा जे भाव प्रकटरूपेण भाषा ध्वनिः सम्यक् रूपेण न श्रूयते। तत्र नेटवर्क् समस्या अस्ति वा? प्रयोगः भाषा अस्यां भाषा महोदय ध्वनिः न श्रूयते सम्यक् रूपेण। अस्मिन् भाषा सम्बन्धे बहवः तत्र अनेकाः परिभाषाः बहिः परिभाषाः विद्यन्ते शास्त्रेषु पाश्चात्यशास्त्रेषु अपि यदुक्तं वागेव विश्वा भुवनानि यज्ञे शतपथ ब्राह्मणे उक्तं महाभाष्ये अपि उक्तं व्यक्तावाची वर्णा जेषां त इमे व्यक्तवाचः एवं भावेन एनेरी स्वीट महोदयेन अपि उक्तं language may be defined as the expression of thought by means of speech sound एवं भावेन तत्र अनेकाः परिभाषाः विद्यन्ते शोधलेख वा शोधप्रबन्धस्य प्रारम्भात् पूर्वमेव तत्र अनेके बिन्दवः सन्ति यथा अनेकाः पद्धतयः अपि सन्ति अनुसन्धानस्य पद्धति शोधप्रबन्धस्य विषयः कीदृशः भवेत् अहं किं कर्तुम् इच्छामि कस्मिन् विषये एव मम शोधप्रबन्धं लिखितुम् इच्छामि तस्यापि आलोचनां वयं करिष्यामः। अत्र अनुसन्धानस्य ये खलु पद्धतयः सन्ति सर्वेक्षण पद्धति शास्त्रीय पद्धति एवं प्रकारेण पद्धतयः अपि सन्ति परन्तु तत्र सर्वत्र मूलं भवति भाषायाः प्रयोगः भाषायाः सुष्ठु प्रयोगार्थं यः खलु मार्गविशेषः नियमविशेषः विद्यते तत् व्याकरण नाम्ना अभिधीयन्ते व्याकरणं यः खलु असाधु शब्देभ्यः साधु शब्दाः विविच्य उपस्थाप्यन्ते इति व्याकरणम् एवं प्रकारेण तत्र प्रथमतः भाष्यकारेण शब्दानुशासनम् इति नाम्ना तेन अभिहितम् तत्र पाणिनि कात्यायन पतंजलि इति मुनित्रयं पुरस्कृत्य पाणिनीयं व्याकरणम् इति नाम्ना अधुना अस्माकं मध्ये भाषा प्रयोग क्षेत्रे पाणिनीय व्याकरण नाम्ना प्रथितिर्विद्यते तत्र पाणिनीय व्याकरणे वा भाषायाः सुष्ठु प्रयोगार्थं ये खलु व्याकरणस्य नियमाः सन्ति अवश्यं ते नियमाः अत्र अनुसर्तव्याः। इतः परं वयम् आलोचयिष्यामः परन्तु यः खलु शोधप्रबन्धः अधुना ऑनलाइन मध्ये तत्र प्रथमतः एब्स्ट्रैक्ट शोधसारः इति विद्यते कुञ्चिका विवरणं विद्यते कीवर्ड्स विद्यते
अधुना तकनीक मध्ये ज्ञान तकनीक ज्ञान मध्ये अस्माकं भाषा प्रयोगः भाषा सौष्ठवं केन प्रकारेण भवेत् परन्तु इतः पूर्वं तस्मिन् विषये अहं कीदृशं शोधकार्यं कर्तुम् इच्छामि शोधस्य का खलु परिभाषा शोधस्य बहवः पर्यायवाचिनः शब्दाः सन्ति शोधः गवेषणा अनुसन्धानम् अन्वेषणं संशोधनं कुत्रचित् संशोधनम् एवं प्रकारेण तत्र क्षम्यतां कुत्रचित् इति विद्यते शोधः शुद्धातोः घञ् प्रत्यये निष्पन्नः अयं शब्दः जः खलु परिमार्जनं परिशोधनां च इति अर्थं बोधयति मनुसंहितायाम् उक्तं मृत्युर्जा शोध्यते शोध्यम् अत्र शोधः नाम तथ्यानां परिशोधनेन नूतनतया किंचित् उपस्थापनम् एवं प्रकारेण तत्र गवेषणा गोयुक्त इस धातु ल्युट् प्रत्यये निष्पन्ना गवेषणा वा निष्पन्नः अयं गवेषणा इति शब्दः गो गवेषणं गवेषणा इति भावेन अयं शब्दः व्यवह्रियते अनुसन्धानं वयं जानीमः अनु सं धा ल्युट् एवं प्रकारेण अनुसन्धानं पुनः अन्वेषणं रिसर्च सर्च नाम अन्वेषणं पुनः पुनः अन्वेषणं नाम रिसर्च शोध प्रबन्धः अहं यदा चिन्तयामि कीदृशं विषयं नेष्यामि कश्चास्य विषयः भवेत् इति चिन्ता अहं चिन्तयामि एकं विषयं नीत्वा तदुपरि समीक्षणं कर्तुं समीक्षातः पूर्वं पुनः पुनः अन्वेषणम् अवश्यं कर्तव्यम् बहूनि पुस्तकानि अवश्यं द्रष्टव्यानि एवं प्रकारेण तत्र गवेषणायाः वा शोध विषयः मनसि अहं प्रथमतः स्थिरीकरिष्यामि वा करोमि तदनन्तरम् अहं शोध विषयस्य स्थिरीकरणात् परम् अहं यदा लिखितुम् इच्छामि तदा अवश्यं शब्दज्ञानं प्रथमतः शब्दज्ञाने एव मम न इतः पूर्वं यदि तत्र पत्रिकायाः शोधपत्रिकायाः तस्याः एव शोधपत्रिकायाः केचित् नियमाः विद्यन्ते तत् अध्ययनम् अवश्यं कर्तव्यम् यथा यस्यां पत्रिकायां प्रबन्ध प्रकाशयिष्यते तस्यां वा तस्याः पत्रिकायाः कदाचित् सम्पादकस्य आवश्यकता अनुसारं प्रबन्धः वा प्रबन्धस्य प्रस्तुतिः करणीया यथा भवितुं भविष्यति तथैव भाषा सौष्ठवं कथं तत्र पूर्णतया वा सारल्येन वा पाठकानाम् अवबोधनार्थं कथा यथा सारल्यं भविष्यति शास्त्रीय मार्ग अन्वेषणं यथा भविष्यति तत्र तस्मिन् विषये अपि ध्यानं देयम् तर्हि शब्दानाम् आबद्धं कर्तुं को उपायः तत्र अन्वेषव्यः यतोहि वयं जानीमः शब्दः भवति यथोक्तम् इतः पूर्वं वागेव विश्वा भुवनानि जज्ञे उक्तं च हरिणा न स्वस्ति प्रत्यय लोके यः शब्दानुगमादृते अनुविद्धमिव ज्ञानं सर्वं शब्देन भासते अतएव अस्य एव शब्दस्य प्रयोगः केन रूपेण अहं सुष्ठुतया कर्तुं शक्नोमि तत् प्रथमतः चिन्तनीयम् शब्दः खलु भाष्यकारेण उच्यते शब्दस्य
तत्र परिभाषा द्वयं भाष्यकारेण तत्र प्रतिपाद्यते महाभाष्ये। येन उच्चारितेन शासनालाङ्गुल ककुदखुर विषाणीनां सम्प्रत्ययो भवति सः शब्दः। पुनश्च प्रतीत पदार्थक लोके ध्वनि शब्दो इति उच्यते इत्यपि तेन संज्ञा विहिता। प्रथमस्य शब्दस्य लक्षणे स्फोटस्य संज्ञा प्रतिपादिता। द्वितीयस्य शब्द ध्वनि रूपस्य शब्दस्य संज्ञा तेन प्रतिपादिता। येन उच्चारितेन शासनालाङ्गुल ककुद खुर विषाणीनां सम्प्रत्ययो जायते इति भावेन जा परिभाषा तेन प्रतिपादिता सर्वदा एव शब्द उच्चारणात् पूर्वं मनसि आगच्छति। ध्वन्यात्मक ऐसा खलु माने प्रतीत पदार्थक लोके ध्वनि शब्द इति उच्यते। अत्र ध्वन्यात्मकः शब्दः। अत्र शब्दो उच्चारणात् पूर्वं यः खलु मया चिन्तितं शोध विषयः भवतु यः विषयः भवतु तत्र स्फोट रूपेण मनसि आगच्छति। परापश्यन्ति मध्यमा वैखरी इति भावेन तत्र चतस्रः वाचः अपि विद्यन्ते। अतएव शब्द विचारणया द्विविधः स्फोटात्मकः ध्वन्यात्मकः। प्रतीत पदार्थक लोके ध्वनि शब्द इति व्याख्याने उद्युत टीकायां नागेशेन अपि उक्तं लोके व्यवहर्तृषु पदार्थबोधकेन प्रसिद्धः श्रोत्रेन्द्रिय ग्राह्यत्वात् वर्ण रूप ध्वनि समूहः एव शब्दः। पुनः तपरस् सूत्रे तपरस्तत् कालस्य इति सूत्रे अपि भाष्ये ध्वनि स्फोटयोः कश्चित् भेदः अपि निरूपितः। स्फोटः शब्दः ध्वनिः शब्दगुणः। एवं प्रकारेण हरिणापि उक्तं द्वावुपादान शब्देषु शब्दो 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 विदो विदुः एको निमित्तं शब्दानाम् अपरार्थे प्रयुज्यते। तदपि गूढतया न गमिष्यामः। अधुना वयं तत्र शब्द प्रयोगार्थं केषाञ्चित् तक्निक् ज्ञानस्य अपि सुष्ठुतया शब्द प्रयोगार्थं केषाञ्चित् तक्निक् ज्ञानस्य अपि प्रयोजनं विद्यते। अहम् अत्रापि पुनः शेर् इति करिष्यामि। तक्निक् ज्ञानस्य वा तक्निक् ज्ञानम् अवश्यं तत्र आवश्यकं। हि ऑनलाइन माध्यमे अथवा लिखने शोध प्रबंध लिखने अधुना अस्मिन् जगति वा अधुनातन समये प्रयोगं कुर्मः। तक्निक् ज्ञानं विना तत्र टङ्कणादिकं कार्यं भविष्यति। इत्येतदर्थं तत्रापि टेक्स्ट प्रोसेसिंग, व्हाट आर द टूल्स ऑफ द तकनीकी इत्यादिकं आवश्यकम् इति before going to continue my research work, but to write the paper of the research for the research magazine by research journal, so when I want to proceed myself to type or to do something through the technical process, so we have to know what is processing. अस्माकम् अवश्यम् एव ज्ञानम् आवश्यकं, विशेषतः छात्राणां कृते, शोध छात्राणां कृते अहम् अत्र प्रतिपादयितुम् इच्छामि। तो what is processing? We have to know the search, तत्र अन्वेषणं कर्तव्यम्। इतः पूर्वं मया प्रतिपादितं शोधस्य पर्यायवाचिनः शब्दाः खलु ये भवन्ति अन्वेषणं, सर्चिंग, पुनः पुनः अन्वेषणं, रिसर्चिंग, सब्स्टिट्यूशन, एडिटिंग इत्यादिकं ज्ञानम् अवश्यं प्रयोजनं शोध प्रबन्धस्य लेखनाय वा भाषा सौष्ठव प्रयोगार्थं।
So we have to know that what is processing, यथा मया उक्तम, searching, various options, substitution, editing, etc. Before that, we have to know the tools of that process, the text editing software. मन्ये सर्वे एव अधुना जानन्ति टङ्कनार्थं वर्ड प्रोसेसर, टेक्स्ट प्रोसेसिंग इत्यादर्थं नोटपैड, पेज मेकर एवं भावेन तत्र बहवः टूल्स मध्ये बहुनि उपकरणानि सन्ति. तो टेक्स्ट डिस्प्ले सॉफ्टवेयर्स आर देयर. There are so many word processor, notepad, page maker, jaduktam maya, PDF reader. But if I don't have knowledge about the techniques of that particular process, it's too much difficult. द्रष्टुम शक्यते वा महोदय? स्क्रीन शेयर भवति वा? भवति भवति. तर्हि टेक्निक्स, तत्र टेक्निक मध्ये टाइपिंग स्किल इति आगच्छति. संक्षेपेण अहं गच्छामि, अहं तत्र अग्रे सरामि. टाइपिंग स्किल आगच्छति. तत्र various options are available in the processors like keyboards, layout, inscripts, etc., etc. So we have to know the minimum knowledge should be required. साधारण ज्ञानस्य, सामान्य ज्ञानस्य तत्र आवश्यकता अवश्यं विद्यते. यत् मया उक्तं, यदि प्रबन्धस्य छायाचित्रं प्रकाश्यते तर्हि प्रबन्धस्य वामभागे अथवा दक्षिणभागे अथवा पार्श्वभागे इत्यस्य ज्ञानार्थं छायाचित्रं नीत्वा कुत्र स्थापनीयम् इत्यस्य ज्ञानम् अवश्यम् आवश्यकम्. टङ्कनादिकं ज्ञानम् आवश्यकम्. So we have to discuss now the Sanskrit text in various scripts. स्क्रिप्ट ज्ञानस्य अवश्यम् आवश्यकम्. अधुना विशेषतः अस्माकं शोधपत्रिकासु, प्रचलितासु शोधपत्रिकासु तत्र सुमहती समस्या विद्यते, महती समस्या विद्यते. विपिन महोदयानां ज्ञानम् अत्र अतीव प्रशंसनीयं. तत्र स्क्रिप्ट इत्यस्य समस्या भवति. यदि अहम् आकृति मध्ये मम पत्रिकायाः संरचनं कर्तुम् इच्छामि आकृति फॉन्ट मध्ये, तर्हि तत्र पेज मेकर मध्ये भविष्यति. यदि अहम यूनिकोड मध्ये नेतुम् इच्छामि, तत्र पेज मेकर मध्ये न भविष्यति. पुनः यदि अहम आकृति मध्ये टङ्कनं कृत्वा प्रेषयिष्यामि, जाह्नवी इत्यस्य पत्रिकायाः कृते मम लेखं प्रेषयिष्यामि, तर्हि तत्र का समस्या भवति? न यूनिकोड इत्यस्य अभावात् तेषां कंप्यूटर मध्ये, संगणक यंत्र मध्ये यदि आकृति इत्यस्य फॉन्ट न विद्यते, तत्रापि तस्य अध्ययनं वा तस्य स्टडी कर्तुम् एडिटर वा संपादकाः कर्तुं न शक्नुवन्ति. अतः तत्र स्क्रिप्ट ज्ञानम् अवश्यं, यद्यपि एतस्य कृते यूनिकोड इत्यस्य फॉन्ट इत्यस्य अवश्यं प्रयोगः करणीयः, सर्वे वयं जानीमः. तथापि आंचलिकानुसारेण कदाचित् यूनिकोड न भवति वा यूनिकोड ज्ञानं न विद्यते. विशेषतः प्राइवेट प्रेस मध्ये यूनिकोड इत्यस्य प्रयोगः ते कर्तुं न शक्नुवन्ति. अतएव देवनागरी स्क्रिप्ट, अदर इंडिक स्क्रिप्ट्स, रोमन स्क्रिप्ट्स, रोमन डाइक्राट इत्यादिकं ज्ञानं, डायलेक्टिक मार्क, डाइक्राटिक मार्क ज्ञानम् अवश्यम् आवश्यकम्. तत्र फोनेटिक, इंस्क्रिप्ट, QWERTY, PT, IAST इत्यादिकं तत्र बहुविधं ज्ञानम् आवश्यकं. परन्तु बहुविधं ज्ञानं परिविहाय अपि साधारणं ज्ञानं यत् आवश्यकं तदपि अस्माकं अवश्यं ज्ञातव्यं. तत्र फोनेटिक मध्ये जे खलु इंस्क्रिप्ट सन्ति, जे खलु सन्ति कॉमन फॉर ऑल इंडिक स्क्रिप्ट्स, वावेल्स, कॉन्सोनेंट्स, स्पेशल कैरेक्टर्स, अथवा यदा अहं विषयस्य किं नामकरणं कर्तुं वा पुस्तकस्य नामकरणकरणार्थं तत्र स्पेशल कैरेक्टर इत्यस्य आवश्यकता विद्यते. रोमन इत्यस्य आवश्यकता विद्यते. तत्र आ इत्यस्य कृते दीर्घवर्णस्य
कीदृशः चिह्नः कीदृशं चिह्नं तत्र प्रयोजनीयं विद्यते तस्यापि ज्ञानम् आवश्यकं विद्यते। अधुना किं भवति, ये खलु शोधछात्राः सन्ति ते एता इत्यादिकं विषय वा इत्यादिकं विषयं न ज्ञात्वा एव अग्रे प्रसरिताः भवन्ति। अस्माकं संस्कृत विषये अधुना माने आधुनिकरणार्थं प्रथमतः शोधछात्राणां कंप्यूटर विषये वा तकनीक ज्ञानस्य विषये अवश्यं शोधछात्राणां कृते व्यवस्था करणीया। अस्माकं महाविद्यालये अपि तत्र रिसर्च मेथडोलॉजी मध्ये कंप्यूटर एंड इंग्लिश तत्र एकः विषयः चयनितः अस्माभिः। यतोहि संस्कृतं भवतु अथवा अन्यः कंप्यूटर ज्ञानस्य आवश्यकता तत्र अहं यदा प्रथमतः उक्तं दृष्टं तकनीक ज्ञानस्य वा शोधस्य गुणवत्ता प्रतिपादनार्थं तकनीक ज्ञानस्य अपि प्रयोजनं विद्यते। यदुक्तं मया इतः पूर्वं यूनिकोड फॉन्ट इत्यस्य इति मध्ये अनेके फॉन्ट आगच्छन्ति यत् संस्कृत 2003 कोकिला इत्यादि पुनश्च एतेषां प्रयोगार्थम् अस्माकं मेशिन् ट्रान्स्लेशन् न भवतु ट्रान्स्लेशन् इत्यपि भवतु। तत्र ट्रान्स्लेशन् कदाचित् हिंदी पुस्तकं विद्यते तत्र हिंदी पुस्तकेषु वा पुस्तकेभ्यः कानिचित् तथ्यानि संगृह्य मम प्रतिपादनं तत्र करणीयम् इत्येतदर्थं तत्र पुस्तकस्य हिंदी पुस्तकस्य ज्ञानम् आवश्यकं। हिंदी भाषायाः वा हिंदी भाषातः अनुवादात्मकं ज्ञानम् अपि तत्र आवश्यकं। कथं नागच्छति तत्र तकनीक मध्ये काचित् समस्या भवति सधिरं प्रचलति चेत् भवतु तत्र अनुवाद विधिनाम् अपि प्रयोजनं ज्ञानम् अनुवाद विधेः ज्ञानम् अपि प्रयोजनम् आवश्यकं विद्यते। अनुवादस्य कृते किंचित् अपरिहार्यं ज्ञानं यथा द्विभाषी ज्ञानं भाषा सौष्ठवं केन उपायेन तत्र वृद्धिः भविष्यति प्रबन्धस्य लेखनाय। यदि अहम् आङ्ग्लभाषायां किंचित् पुस्तकं पश्यामि आङ्ग्लभाषा पुस्तकतः किंचित् ज्ञानं मया उक्तं पुनः पुनः अन्वेषणम् it does not mean only in the Sanskrit books. So we can see the Hindi books, English books, Bengali books, Oriya books इत्यादि ये खलु भाषा माने तत्र पुस्तक मध्ये जाः भाषाः प्रयुक्ताः विद्यन्ते तासां भाषाणाम् अवश्यं ज्ञानम् आवश्यकं विद्यते। अतएव मुख्यतः अनुवादस्य कृते किम् अपरिहार्यं न द्विभाषी ज्ञानम्। अहं यदि भीमालंकार महोदयस्य महाभाष्य अपूर्वविधयः इति पुस्तकं संगृह्य पठनं कर्तुम् इच्छामि ततः एव किंचित् तथ्यम् आहर्तुम् इच्छामि। यतोहि अनुसन्धानस्य जाः खलु पद्धतयः सन्ति तत्र यथा सर्वेक्षण पद्धतिः, समीक्षात्मक पद्धतिः, शास्त्रीय पद्धतिः, भाषा वैज्ञानिक शैल्यां वैज्ञानिक पद्धतिः, तुलनात्मक पद्धतिः, समस्यामूलक पद्धतिः, क्षत्रिय अध्ययन पद्धतिः। अहं यदा एकं शोध विषयं तत्र उपस्थापनं वा लिखितुम् इच्छामि तत्र का पद्धतिः अनुसरणीया इत्यस्यापि ज्ञानम् आवश्यकम्। यदि अहं सर्वेक्षण पद्धतिः वा पद्धत्या मम शोधकार्यं सम्पन्नं कर्तुम् इच्छामि तर्हि शोधपद्धतिः सर्वेक्षण पद्धत्या किं भवति
न अनया पद्धत्या अहम कुत्रचित् गत्वा सर्वेक्षणं कर्तुं शक्नोमि, पुनः पुस्तकानाम् अन्वेषणं कृत्वा तत्रापि सर्वेक्षणं कर्तुं शक्नोमि, समीक्षात्मक पद्धत्या अपि पुस्तकानां संगृह्य तेषाम् अध्ययनं कृत्वा ततः एव तथ्यानि संगृह्य पुनः अत्र उपस्थापनं कर्तुं शक्नोमि। एवं प्रकारस्य कर्तुं शक्नोमि शोध प्रबन्धस्य कृते। तत्र अनुवाद ज्ञानं यथा मया अत्र प्रतिपादितं द्विभाषी ज्ञानं, द्वयोः भाषयोः भाषाबोधन क्षमता अवश्यम् अनुसरणीया, शुद्ध लेखन पद्धतिः अवश्यम् अनुसर्तव्या। व्याकरण ज्ञानं वयं जानीमः, द्वयोः भाषयोः व्याकरणगत नियमानां ज्ञानम् अपि अवश्यम् आवश्यकम्। हिंदी भाषा भवतु, संस्कृत भाषा भवतु, अन्या कापि भाषा भवतु, व्याकरण ज्ञानं विना तेषां तत्र कर्तुं न शक्नुमः, उपयुक्त रूपेण भाषायाः प्रयोगं कर्तुं न शक्नुमः। So we know that उक्तं च चारुदेव शास्त्रिणा ट्रांसलेशन इत्यस्य महत्त्वं तत्र प्रतिपादनं कृत्वा, translation of one language into another is no easy task. A correct and faithful reproduction of ideas couched in one language into another different from it in various respects is a sure test of one's proficiency in linguistic studies. चारुदेव शास्त्रिणा उक्तम्। अतएव तत्र अनुवाद विधयः अपि सन्ति। अनुवाद शिक्षणे तत्र विधित्रयं विद्यते। अहं सविस्तरम् आलोचनाम् अत्र न करोमि अनुवाद विषये, यतोहि अस्माकं शोधपद्धत्याः वा पत्रिकायां कस्यांचित् पत्रिकायां पत्र प्रेषणार्थं वा मम शोधप्रबन्धस्य प्रकाशनार्थं तत्रापि बहवः नियमाः विद्यन्ते। तत्र अनुवाद शिक्षण विधित्रयं प्रथमतः शब्दानुवादः, छायानुवादः, तथ्यानुवादः इति विधित्रयं विद्यते। शब्दानुवादः नाम श्रुतभाषायाः प्रत्येकेषां शब्दानां लक्ष्यभाषायां यथावत् अनुवादः। श्रुतभाषा नाम जासां भाषाणाम् अनुवादः भविष्यति। अहं यदि संस्कृत भाषायां वा जो हिंदी भाषाणाम् अनुवादं कर्तुम् इच्छामि सा भवति श्रुतभाषा। लक्ष्यभाषा यस्यां भाषायाम् अनुवादः भविष्यति नाम अहं यदि संस्कृते अनुवादं कर्तुम् इच्छामि सा भाषा भवति लक्ष्यभाषा। तो एवं प्रकारेण शब्देभ्यः अपि शब्दानाम् अनुवादः भवति। सूक्तयः लोकोक्तयः तत्र सन्ति। अत्र लोकोक्तीनां सूक्तीनां न अन्तर्भुक्ताः भविष्यन्ति। पुनश्च छायानुवादः अनुच्छेदानां भावानुसारेण यत्र अनुवादः विधीयते तत्र भावानुवादः अथवा यस्य अपरं नाम भवति छायानुवादः। भावानुवादस्य गुणाः सन्ति यथा भावबोधन क्षमता, भावाभिव्यक्तेः वृद्धिः, विषयगततत्त्वम्। एवं प्रकारेण तत्र बिन्दुत्रयं विद्यते भावानुवादस्य कृते। भावानुवादस्य दोषाः अपि सन्ति, भाषाशैल्याः उपेक्षा वर्तते। तथ्यानुवादः अत्र शब्दानुवादेन सह भावानुवादस्य तत्र मिश्रणं क्रियते तन्नाम तथ्यानुवादः। माने तथ्यस्य अत्र महत्त्वं विद्यते, तथ्यानाम् अपि प्राधान्यं विद्यते। यथा अत्र शब्दानां प्राधान्यम् अर्थात् मूललेखस्य अनुच्छेद इव प्रतीयते। मूलच्छेद लेखस्य अनुच्छेदः यथा शब्दानां प्राधान्यं तत्र तथैव तथ्यानाम् अपि प्राधान्यं विद्यते। एतद् व्यतिरिच्य पुस्तकविधिः, तुलनात्मकविधिः एवं प्रकारेण तत्र बहवः विधयः निर्धारिताः विद्यन्ते। गवेषणापत्रं सर्वथा अति शुद्धं भवेत्। तत्र नामकरण विषये यदि चर्चां करिष्यामः
संक्षेपः भवेत्। अल्पाक्षरम संदिग्धम सारवत विश्वतो मुखम इति नियमं पुरस्कृत्य इति सूत्र लक्षणं पुरस्कृत्य नामकरणम् अपि विधेयम्। तत्र तेन भाषा सौष्ठवं वा नामकरणस्य जः जत् महत्त्वं विद्यते, जा शैली विद्यते, जत् सौन्दर्यं विद्यते तत् अवश्यं भविष्यति। तत्र विषयगतस्य वा विषयगत तत्त्वस्य केवलम् उपस्थापनं कर्तव्यं, विषयगत तत्त्वम्। एवं प्रकारेण प्रथमतः तत्र चिन्तनीयं मातृका प्रस्तुतिः। यद्यपि तकनीक मध्ये अपि मातृका प्रस्तुतेः ज्ञानं विद्यते तकनीक मध्ये, तो गर्भे प्रति पत्रस्य दैर्घ्यः प्रस्थः तत्र कति माने ये वर्ड फाइल मध्ये दैर्घ्यः कीदृशः वा कति दैर्घ्य सन्निवेशः करणीयः तदपि चिन्तनीयम्। तदनन्तरं रुचिगद्गीतः मातृकायाः उपस्थापनं तत्र करणीयम्, येन सम्पादकस्य बोधने, तत्र पत्रिका सम्पादकस्य बोधने यथा काठिन्यं न भविष्यति तथैव बिन्दूनां हाइलाइट अपि करणीयम्। टाइपिंग मध्ये वा पार्श्वभागः मार्जिन, पृष्ठ सम्पादनं, पेजिनेशन इत्यादिकम् अपि करणीयम्। पुनः तत्र पद्धति अनुसरणं यदुक्तं मया इतः पूर्वं शास्त्रीय यदि अनुसन्धानस्य जाः खलु पद्धतयः विद्यन्ते, यदुक्तं मया इतः पूर्वं सर्वेक्षण पद्धतिः, शास्त्रीय पद्धतिः, तुलनात्मक पद्धतिः, समस्यामूलक पद्धतिः, क्षत्रियादायन पद्धतिः, एवं प्रकारेण जाः खलु पद्धतयः सन्ति, का पद्धति मम पत्र मध्ये आगच्छति इत्यपि चिन्तनीयम्। यदि शास्त्रीय पद्धतिः नाम आलोचनात्मिका पद्धतिः, अत्र गवेषकस्य ध्यानं ग्रंथ विवेचने देयम्। काव्यशास्त्रीयम् अध्ययनं, व्याकरणशास्त्रीयम् अध्ययनं, भाषावैज्ञानिकम् अध्ययनं, तत्रापि मनोवैज्ञानिक पद्धतिः अपि अनुसरणीया सर्वेषु वा सर्वासु पद्धतिषु, सर्वेषु विधिषु। एवं प्रकारेण यदि अहं तुलनात्मक पद्धतिः इति अनया पद्धत्या कार्यं कर्तुम् इच्छामि तर्हि सा पद्धतिः अवश्यं तुलनात्मक पद्धतिं स्वीकृत्य, यदि अहं साहित्य व्याकरणयोः इति अनयोः शास्त्रयोः किञ्चित् विषयं गृहीत्वा शोधकार्यं कर्तुम् इच्छामि, तत्र तुलनात्मक पद्धति, पुनश्च एकस्मिन् शास्त्रे अपि विषयद्वयं संगृह्य, विषयद्वयस्य तत्त्वानि संगृह्य तत्रापि पद्धति तुलनात्मक पद्धत्या कार्यं कर्तुं शक्नोमि। शोध संदर्भ ग्रंथस्य प्रस्तुतिः अपि करणीया गवेषणा कार्यस्य उपस्थापनार्थं। शोध प्रबन्धस्य साधारण रेखाचिन्तनं, प्रधान प्रणाली का भविष्यति, तत्र प्रारंभिक प्रणाली कीदृशी भविष्यति, शीर्षक पृष्ठं वा शीर्षक पृष्ठे किं च नामकरणं भविष्यति, संदर्भ ग्रंथसूची का भविष्यति, एतादृश ज्ञानम् अपि तत्र आवश्यकम्। सर्वेषु वा सर्वासु पद्धतिषु सर्वत्र एव शब्द ज्ञानम् अवश्यं वा भाषा सौष्ठवम् अवश्यं, भाषा सौष्ठव विषये, शब्द ज्ञान विषये अवश्यं ध्यानं देयम्। समयः विद्यते वा? तेन अत्र उपस्थापनं कर्तुम् इच्छामि। तत्र बहूनि तथ्यानि विद्यन्ते। तत्र डाटाबेस मैनेजमेंट यथा यदुक्तं मया सर्वेक्षण पद्धति, in this paddhati we have to know the database management, because we have to collect the data from here and there, sthanantareshu
तत्र तथ्यानां संग्रहणम् आवश्यकम्. The uses of database तथा प्रोग्रामिंग थ्रू द टेक्निकल माने तकनीक ज्ञानस्य का आवश्यकता अस्माकं शोध सन्दर्भे गुणवत्ता परक शोध संबंध सन्दर्भे तत्र प्रोग्रामिंग थ्रू SQL प्रोग्रामिंग थ्रू अदर लैंग्वेजेस how na softwares we have to know the MS Excel what MS Excel MS Access PLSC बेस नोटपैड एवं प्रकारेण तत्र स्पेस इत्यस्य प्रयोगः टैब इत्यस्य प्रयोगः ये खलु तत्र लेआउट मध्ये अथवा कीबोर्ड मध्ये सन्ति तेषां प्रयोगः अवश्यः साधनीयः. रिलेशनल डाटाबेस सिस्टम so interconnector multiple databases are there we have to know particularly what is the database in Sanskrit in Sanskrit language when I want to start जदा अहं मम भाषासौष्ठवस्य प्रतिपादनं कर्तुम् इच्छामि भाषाशैल्याः परिवर्तनं कर्तुम् इच्छामि भाषायाः सुष्ठु प्रयोगः in Sanskrit we have to know what are they Dhatu, Shabdaru, dictionary, history of literature. These are the databases in Sanskrit research, in Sanskrit language. तो संगणक यंत्रस्य प्रयोगः भाषासौष्ठवस्य परिवर्धनाय एतादृशं ज्ञानम् अपि अवश्यम् आवश्यकं. तो धातुरूपाणां ज्ञानं शब्दरूपाणां ज्ञानं डिक्शनरी इत्यस्य अपि ज्ञानम् एतद् व्यतिरिच्य अत्र प्रतिपादनं हिस्ट्री ऑफ लिटरेचर. अहम् अत्र एकं वाक्यं प्रतिपादयितुम् इच्छामि तस्मिन् वाक्ये कः धातुः प्रयुक्तः भवेत् पुनश्च वाच्य परिवर्तन ज्ञानमपि तत्र आवश्यकं. सः गच्छति तेन गन्तव्यः इति अनयोः मध्ये तत्र एषा अस्माकं संस्कृत भाषा अस्माकं तत्र मम कथनस्य तात्पर्यं कदाचित् कर्मवाच्यस्य सौष्ठवं सौन्दर्यं कर्तृवाच्यात् अधिकं विद्यते कदाचित् कर्तृवाच्यस्य अपि सौन्दर्यं कर्मवाच्यात् विद्यते. अतएव धातुरूपाणां ज्ञानं सन्नन्तरूपस्य ज्ञानं जङ्लुङन्तरूपस्य ज्ञानम् अपि आवश्यकं. तेनैव उपायेन शब्दरूपाणां डिक्शनरी ज्ञानं तु अवश्यं प्रतिमुहूर्तं तस्य आवश्यकं विद्यते. शब्दज्ञानार्थं यथोक्तं हरिणा न स्वस्ति अनुगमादृते अनुविद्धमिदं ज्ञानं सर्वं शब्देन भासते. अत्र शब्दो नाम डिक्शनरी इत्यतः शब्द संहारं ग्रहीतुं शक्यते. पुनश्च हिस्ट्री ऑफ लिटरेचर कस्मिन् विषये मम शोध प्रबन्धः प्रचलति तस्य एव विषयस्य कश्च इतिहासः सः अपि तस्यापि इतिहासस्य ज्ञानम् अवश्यम् आहर्तव्यं. शोध प्रसंगे भाषा सौष्ठवे अहं महोदय अधिकतया अत्र प्रतिपादयितुं न इच्छामि. बहवः विद्वांसः सन्ति विचाराः करिष्यन्ति. सर्वेभ्यो नमो नमः. अहम् अत्र आगत्य धन्यम् अनुभवामि. सञ्चालकेभ्यो नमो नमः. ये खलु विश्वविद्यालयीयाः अधिकारिणः सन्ति कार्यक्रमेषु ये खलु प्रत्यक्षरूपेण परोक्षरूपेण वा भागग्रहीतारः सन्ति तेभ्यो नमो नमः. धन्यवादः. जयतु संस्कृतं जयतु भारतं जयतु संस्कृतं. Thank you, sir. You have nicely explained all the technical terms and all technical dimensions related to research work. अहं स्मरामि किरातार्जुनीये महाकवि भारविः कथयति सशौष्ठवौदार्य विशेषशालिनीं निश्चितार्था मिति वाचमाददे.
तो शोधप्रबन्धनिर्माणे तु भाषासौष्ठवस्य महती आवश्यकता भवत्येव। तत्रापि तकनीक् सन्दर्भे भवन्तः यत् किमपि उक्तं तद् श्रुत्वा श्रुत्वा श्रावं एतादृशी स्थितिः अस्ति। यथा शाकुन्तले कथयति, गच्छति पुरः शरीरं, शरीरं तु अग्रे गच्छति किन्तु अग्रे मनः गच्छति। पुनः श्रवणार्थं गच्छति। यतोहि कालः वयं सर्वे कालाधीनाः भवामः। एतस्मात् कारणात् अहं वारं वारं धन्यवादं वितीर्य